ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कोमशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ बेरुण्डा दिशं मे पातु कौनपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महाव्रजेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु त्विती मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शाश्वदेवताः कुलसुन्दरी अधो नील पताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहीन्द्रियमनः प्राणाज्वलाला माली निविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान्मदादपि पापान् मां सर्वतः शोकात् सङ्गाच्छ यात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रतिः नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु रुक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तार्चारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मं गजाश्वद्वीपि पञ्चास्य तार्चारूढाकि लायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्यं कवचं सर्वरक्षकं कदाचित् नाशुभं पश्येत् सर्वद आनन्दम् अस्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी।